सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। स्थिरं मनः। सर्वधर्मसम्मेलने भागवहनस्य अनन्तरं स्वामिनः विवेकानन्दस्य ख्यातिः सर्वत्र प्रसृता। अमेरिकादेशस्य विविधेषु भागेषु तदीयस्य भाषणस्य आयोजनमपि प्रवृत्तम्। तस्य उपदेशवचनानि श्रोतुं जनाः महता प्रमाणेन उपस्थिताः भवन्ति स्म। भौतिकवादिनां तेषां मनसि विवेकानन्दस्य विषये सन्देहः अपि आसीत्। अतः ते सभायाम् अनेकविधान् प्रश्नान् पृच्छन्ति स्म। कदाचित् भाषणावसरे विवेकानन्दः अवदत्, यः तत्त्वसाक्षात्कारं प्राप्तवान् स्यात् सः ब्राह्मस्थितिविषये आस्थारहितः भवति। या कापि स्थितिः तं न विचालयति इति। श्रोतारः विवेकानन्दस्य एतस्मिन् वचने विश्वासं न प्राप्तवन्तः। तैः निर्णीतं यत् एतस्य परीक्षा करणीया एव इति। कदाचित् तैः विवेकानन्दस्य भाषणम् आयोजितं। भाषणार्थं काष्ठमयी वेदिकाः तैः सज्जीकृता। सा उन्नता, अधोभागे रिक्ता च आसीत्। तस्याः उपरि आसनादिकं संस्थापितम्। यथासमयं भाषणम् आरब्धम्। विवेकानन्दः स्फूर्तिदायिन्या शैल्या भाषणम् अनुवर्तितवान्। सः भाषणे पूर्णतः लीनः जातः। किन्तु तावता महान् स्फोटशब्दः श्रुतः। सभां परितः द्वित्रेषु स्थलेषु स्फोटनं दृष्टम्। वेदिकायाः अधः अपि स्फोटनशब्दः श्रुतः। एतस्मात् श्रोतारः अस्वस्थचित्ताः जाताः। किन्तु विवेकानन्दः तु यथापूर्वं भाषणे मग्नः। अल्पे एव काले सभायां शान्तता दृष्टा। कार्यक्रमः निर्विघ्नतया परिसमाप्तः च। भाषणावसरे विवेकानन्दस्य मुखे चिन्ता, भीतिः च न दृष्टा एव। एतत् लक्षितवन्तः आयोजकाः नितरां विस्मिताः जाताः। कार्यक्रमसमाप्तेः अनन्तरं ते विवेकानन्दं प्रणम्य, भवतः परीक्षणाय अस्माभिः स्फोटनादिकं कारितम्। भवान् तु स्थितप्रज्ञः इव एव आसीत्। भवतः कथने आचरणे च समानता एव दृश्यते। अद्य अस्माभिः वास्तविकसाधोः दर्शनं प्राप्तम् इति उक्त्वा क्षमां याचितवन्तः। सर्वं श्रुतवतः अपि विवेकानन्दस्य मुखे सः एव मन्दहासः आसीत्, यश्च सर्वदा तत्र विलसति स्म।